श्री वीतरागाय नमः। ओम नमो अर्हते भगवते श्रीमते पांच तीर्थंकराय द्वादश गण परिविष्ट शुक्ल ध्यान पवित्राय सर्वाज्ञ स्वयंभुवे सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रैलोक मही व्याप्ताय अनंत संसार चक्र परिमर्दनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत सुखाय अनंत वीर्याय त्रैलोक वसंकराय सत्य ज्ञानाय सत्य ब्राह्मणे धनन फणा मंडल मंडिताय ऋषि हारिका श्रावक श्राविका प्रमुख चतुर्संग अवसर विनाशनाय घातिकर्म विनाशनाय अघातिकर्म विनाशनाय वं छिन्न छिन्न भिन्न भिन्न मृत्युम सर्व देश मारेम सर्व विस्मारेम सर्व वेताल साकनि भयम सर्ववेदनीयम सर्वमोहिनीयम सर्व कर्माष्टकम छिन्न छिन्न भिन्न भिन्न। ओम सुदर्शन महाराज मम चक्र विक्रम तेजोवल सौर वीर शांतिम कुरु कुरु सर्व जनानंदनम सर्वभव्यानंदनम सर्व गोकुलानंदनम सर्व ग्राम नगर खेट करवर मत्तन पत्तन दौणमुख संबहानंदनम सर्वलोकानंदनम शीघ्रम यत् सुखम तेषु लोकेषु व्याधिर्विष्णुवाजितम आव्यं झे महारोग्यं स्वस्तिरस्तु विधीयते। शिमस्तु सिंहस्तु जीवस्तु नित्यमारुमस्तु सर्वेषां पुष्टिस्तु तुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु आवृद्धिरस्तु कुल गोत्र धनधानं सदास्तु रोगापमृत्यु विनाशनाय सर्व परग्रह सिद्धो विनाशनाय सर्व क्षामट अमर विनाशनाय। ओम ह्रां ह्रीं ह्रूं ह्रौं ह्रा अस्या उषा नमः सर्वदेश चतुर्विध संघस्य तथैव सर्वेषु तथैव शांतिरकर्ता सर्व शांतिं शांतिरकर्ता श्री अभिषेक जी मौई वाले समस्त परिवार श्री गौरव जैन रजनी जैन मीरू जैन समस्त परिवारस्य है एवं संस्थानम अभयदानम ज्ञानदानम गुरुकुल परिवारस्य है सर्वशांतिं कुरु कुरु तुष्टिं कुरु कुरु पुष्टिं कुरु कुरु वसः स्वाहा। शांति स्नानं शांति निरंतर तपोभावितानं शांति कसाय जय जम्बित विमानं शांति स्वभाव महिमानमुपागतानं संपूजिकानां प्रतिपालकानां यतीन सामान तपोधनानं देशस्य राष्ट्रस्य पुरस्य राज्ञ करोतु शांतिं भगवज्जनेन्द्र करोतु शांतिं भगवज्जनेन्द्र करोतु शांतिं भगवान् जिनेन्द्र।